वन्दे वैकुण्ठसेनान्यं देवं सूत्रवती सखं यद्वेत्रशिखरस्पन्दे विश्वमेतद्व्यवस्थितं शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये यस्य द्विरदवक्त्राध्याः पारिषद्याः परस्य तं विघ्नं निघ्नन्ति सततं विश्वक्सेन तमाश्रये सूत्रवतीसमेताय श्रीमते विश्वक्सेनाय नमः ॐ श्रीमत्सूत्रवतीनाथाय नमः ॐ श्रीविश्वक्सेनाय नमः ॐ चतुर्भुजाय नमः ॐ सेनान्याय नमः ॐ श्रीसहस्तावलम्बदाय नमः ॐ सर्वारम्भेषु सम्पूज्याय नमः ॐ गजास्यादिपरिवृताय नमः ॐ सर्वदा सर्वकार्येषु सर्वविघ्ननिवर्तकाय नमः ॐ धीरोदात्ताय नमः ॐ सुचये नमः ॐ दक्षाय नमः ॐ माधवाज्ञाप्रवर्तकाय नमः ॐ हरिसङ्कल्पतो विश्वसृष्टिस्थितिलयादिकृते नमः मुद्राय विश्वनियन्त्रे नमः ॐ नियतात्मवते नमः ॐ विष्णुप्रतिनिधये नमः ॐ श्रीमते नमः ॐ विष्णुमार्गानुगाय नमः ॐ सुधिये नमः ॐ शङ्खिने नमः ॐ चक्रिणे नमः ॐ गदिने नमः ॐ सा नमः ॐ नानाप्रहरणायुधाय नमः ॐ सुरसेनानन्दकारिणे नमः ॐ दैत्यसेनभयङ्कराय नमः ॐ अभियात्रे नमः ओम प्रहर्त्रे नमः ॐ सेनानयविशारदाय नमः ॐ निवारकाय नमः ॐ सौरिवीरकथालापिने नमः ॐ यज्ञ विघ्नकरान्तकाय नमः ॐ कटाक्षमात्रविज्ञातविष्णुचित्ताय नमः ॐ चतुर्गतये नमः ॐ सर्वलोकहितकाङ्क्षिणे नमः ॐ सर्वलोकाभयप्रदाय नमः ॐ आजानुबाहवे नमः ॐ सुशिरसे नमः ॐ सुललाटाय नमः ॐ सुनासिकाय नमः ॐ पीनवक्षसे नमः ॐ विशालाक्षाय नमः ॐ मेगम्भीरनिस्वणाय नमः ॐ सिंहमध्याय नमः ॐ सिंहगतये नमः ॐ सिंहाक्षाय सिंहा सिंहा नमः सिंहविक्रमाय नमः ॐ किरीटकर्णिकामुक्ताहारकेयूरभूषिताय नमः ॐ अङ्गुलीमुद्रिकाभ्राजदङ्गुलये नमः ॐ स्मरसुन्दराय नमः ॐ यज्ञोपनीतिने नमः ॐ सर्वोत्तरोत्तरीयाय नमः ॐ सुशोभनाय नमः ॐ पीताम्बरधराय नमः ॐ स्रज्ञिने नमः ॐ दिव्यगन्धानुलेपनाय नमः ॐ रम्योर्ध्वपुण्ड्रतिलकाय नमः ॐ दयाञ्चितदृगञ्चलाय नमः ॐ अस्त्रविद्यास्पुरन्मूर्तये नमः ॐ रसनासोऽभिमध्यमाय नमः ॐ कटिबन्धत्सरुण्यस्तखड्गाय नमः ॐ हरिनिषेविताय नमः ॐ रत्नमञ्जुलमञ्जीरसिञ्जानपदपङ्कजाय नमः ॐ मन्त्रगोत्रे नमः ॐ अतिगम्भीराय नमः ॐ दीर्घदर्शिणे नमः ॐ प्रतापवते नमः ॐ सर्वज्ञाय नमः ॐ सर्वशक्तये नमः ॐ निखिलोपायकोविदाय नमः ॐ अतीन्द्राय नमः ॐ प्रमत्ताय नमः ॐ वेत्रदण्डधराय नमः ॐ प्रभवे नमः ॐ समयज्ञाय नमः ॐ सुभाचाराय नमः ॐ सुमनसे नमः ॐ सुमनसःप्रियाय नमः ॐ मन्दस्मिताञ्चितमुखाय नमः ॐ श्रीभूलीलाप्रियङ्कराय नमः ॐ अनन्तगरुडादीनां प्रियकृते नमः ॐ प्रियभूषणाय नमः ुतिङ्करवर्गस्य तत्तत्कार्योपदेशकाय नमः ॐ लक्ष्मीनाथपदाम्बोधषट्पदाय नमः ॐ षट्पदप्रियाय नमः ॐ श्रीदेव्यनुग्रहप्राप्तद्वयमन्त्राय नमः ॐ कृतान्तविदे नमः ॐ विष्णुसेवितदिव्यस्र अम्बरादिनिसेवित्रे नमः ॐ श्री नमः ॐ श्री नमः ॐ सौम्यमूर्तये नमः ॐ प्रसन्नात्मने नमः ॐ करुणावरुणालयाय नमः ॐ गुरुपङ्क्तिप्रधानाय नमः ॐ श्रीषगोपमुनेर्गुरवे नमः ॐ मन्त्ररत्नानुसन्धात्रे नमः ॐ न्यासमार्गप्रवर्तकाय नमः ॐ वैकुण्ठसूरिपरिषन्निर्वाहकाय नमः ॐ उदारधी नमः ॐ प्रसन्नजनसंसेव्याय नमः ॐ प्रसन्नमुखपङ्कजाय नमः ॐ साधुलोकपरित्राते नमः ॐ दुष्टशिक्षणतत्पराय नमः ॐ श्रीमन्नारायणपदशरणत्व प्रबोधकाय नमः ॐ श्रीवैभवख्यापैत्रे नमः ॐ स्ववसंवदमाधवाय नमः ॐ विष्णुना परमं साम्यमापन्नाय नमः ॐ देशिकोत्तमाय नमः ॐ श्रीमते विश्वक्सेनाय नमः सर्वलोकरक्षका विश्वक्सेन पाहि मां सकलपापनासका विश्वक्सेन रक्षमां सर्वलोकरक्षका विश्वक्सेन पाहि माम सकलपा उपनासका विश्वक्सेन रक्षमा नित्यसूरिवन्दिता विश्वक्सेन पाहि सकलसेनानायका विश्वक्सेन रक्षमा सर्वलोकरक्षका विश्वक्सेन पाहि सकलपापनासका विष्वक्सेन रक्षमा